आवृतम् आवृतम् ज्ञानम् ज्ञानम् एतेन एतेन ज्ञानिनः ज्ञानिनः नित्य नित्य वैरिणा वैरिणा काम रूपेण रूपेण कौन्तेय कौन्तेय दुष्पूरेण दुष्पूरेण अनलेन अनलेन च च आवृतं ज्ञानमेतेन आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय कामरूपेण कौन्तेय दुष्पूरेणानलेन च दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणा नलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय ದ ಆಫ್ ಆಫ್ ಡಿಸರ್ನಿಂಗ್ ಕವರ್ಡ್ ಫಾರ್ಮ್ ಡಿಸರ್ ವಿಚ್ರ್ ಸ್ಯಾಟಿಸ್ಫೈಡ್ ಅಂಡ್ ಬರ್ನ್ಸ್ ಲೈಕ್ ಫೈರ್ ಓ ಸನ್ ಆಫ್ ಕುಂತಿ ಓ ಕುಂತಿಯ ಪುತ್ರನೇ ಎಂದಿಗೂ ತೃಪ್ತಿಯಾಗದ ಮತ್ತು ಬೆಂಕಿಯಂತೆ ಸುಡುವ ಅತೃಪ್ತ ಬಯಕೆಗಳು ಅತ್ಯಂತ ವಿವೇಚನಾಶೀಲರ ಜ್ಞಾನವನ್ನು ಸಹ ಪ್ರಬಲ ವೈರಿಯಂತೆ ಆವರಿಸುತ್ತದೆ ಇಂದ್ರಿಯಾಣಿ ಇಂದ್ರಿಯಾಣಿ ಮನಃ ಮನಃ ಬುದ್ಧಿ ಬುದ್ಧಿ अस्य अधिष्ठानम् अधिष्ठानम् उच्यते उच्यते एतैहि एतैहि विमोहयति विमोहयति एषः एषः ज्ञानम् ज्ञानम् आवृत्य आवृत्य देहिनम् देहिनम इन्द्रियाणि मनो बुद्धिर् इन्द्रियाणि मनो बुद्धि अस्याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष एतैर्विमोहयत्येष ज्ञानमावृत् ्यदेहिनम् ज्ञानमावृत्य देहिनम् इन्द्रियाणि मनो बुद्धिर् अस्याधिष्ठानमुच्यते इन्द्रियाणि मनो बुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् इन्द्रियाणि मनो बुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् Indriyanimano buddhair asyadheshtana muchyate etair vimohayatyesha nyanama vritya dehinam. The senses, mind, and intellect are said to be breeding grounds of desire. Through them, it clouds one's knowledge. ಸೋಲ್ ಇಂದ್ರಿಯಗಳು ಮನಸ್ಸು ಮತ್ತು ಬುದ್ಧಿಯು ಬಯಕೆಯ ಸಂತತಿಯ ನೆಲೆಗಳು ಅವುಗಳ ಮೂಲಕ ಒಬ್ಬರ ಜ್ಞಾನವು ವಿಮೂಢತೆಗೆ ಒಳಗಾಗಿ ಸಾಕಾರಗೊಂಡ ಆತ್ಮವು ಮೋಸಕ್ಕೆ ಒಳಗಾಗುತ್ತದೆ तस्मात, तस्मात, त्वम, त्वम, इंद्रियानी, इंद्रियानी, आदो, आदो, नियम्य इंद्रिया इंद्रििया आदौ आदौम्य निम्य भरत भरत ऋषभ वृषभ पापह प्रजहि एनम् एनम् ज्ञान ज्ञान विज्ञान विज्ञान नाशनम् तस्मात् त्वमिन्द्रियाण्यादौ तस्मात् त्वमिन्द्रियाण्यादौ तस्मात्त्वमिन्द्रियाण्यादौ भरतर्षभ नियम्य भरतर्षभ पाप्मानम् प्रजहि ह्येनम् पाप्मानम् प्रजहि ह्येनम् ज्ञानविज्ञाननाशनम् ज्ञानविज्ञाननाशनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ तस्मात् त्वमिन्द्रियाण्यादौ भरतर्षभ पाप्मानम् प्रजहि ह्येनं ज्ञानविज्ञाननाशनम् पाप्मानम् प्रजहि ह्येनम् ज्ञानविज्ञाननाशनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानम् प्रजहि ह्येन ज्ञानविज्ञाननाशनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पापमानं प्रजहि केनम् ज्ञानविज्ञाननाशनम् Therefore O best of the bharatas in the very beginning bring the senses under control and slay this enemy called desire which is the embodiment of sin ನಾಲೆ ರಿಯಲೈಸೇಷನ್ ಆದುದರಿಂದ ಓ ಭರತರಲ್ಲಿ ಶ್ರೇಷ್ಠನೆ ಪ್ರಾರಂಭದಲ್ಲಿಯೇ ಇಂದ್ರಿಯಗಳನ್ನು ಹತೋಟಿಗೆ ತಂದು ಪಾಪದ ಮೂರ್ತ ರೂಪವಾದ ಮತ್ತು ಜ್ಞಾನ ಮತ್ತು ಸಾಕ್ಷಾತ್ಕಾರವನ್ನು ನಾಶ ಮಾಡುವ ಬಯಕೆಯೆಂಬ ಈ ಶತ್ರುವನ್ನು ಸಂಹರಿಸು